हम आप लोगों के लिए हर शुक्रवार को बहुत ही चमत्कारी विष्णु जी का ब्रह्मांड मंत्र लेकर आते हैं। आज का यह जो विष्णु मंत्र है, इसे आपको जाप भी नहीं करना पड़ेगा। मात्र आप इसे 21 बार सुन लीजिए, सिर्फ 1 मिनट ही लगेगा। अगर आप इतना भी नहीं कर सकते हैं तो आपका हिंदू होना व्यर्थ है। सुनते ही इस मंत्र में इतना प्रभाव है कि यह डायरेक्ट अपना असर आपके ऊपर ही शुरू कर देगा और तुम जितना पैसा मांगोगे उतना पैसा आधे से 1 घंटे में ही मिल जाएगा, या हो सकता है कुछ समय भी लग जाए। कुल मिलाकर बात यह है कि यह मंत्र गरीबी को खत्म करने का कार्य करेगा। यदि आप भी निर्धन और गरीबी में जीवन व्यतीत कर रहे हैं तो यह मंत्र आपके लिए वरदान है। इसे अनदेखा बिल्कुल भी ना करें। 21 बार जरूर सुने, आपको इसका फायदा अवश्य होगा और आपको खूब धन की प्राप्ति भी होगी। तो चलिए भक्तों, शुरू करते हैं। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते। मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते मुकुन्दनाय श्री अनिरुद्धाय धनं प्रदाय मम स्वाहा। मम योगेश्वरं श्री नारायणाय लोकदेवाय भगवते।